श्री परमात्मने नमः श्री परमात्मने नमः अथ पञ्चमोऽध्यायः अथ पञ्चमोऽध्यायः अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच संन्यासं कर्मणां कृष्ण संन्यासं कर्मणां कृष्ण संन्यासं कर्मणां कृष्ण संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि पुनर्योगं च शंससि पुनर्योगं च शंससि पुनर्योगं च शंससि संन्यासं कर्मणां कृष्ण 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 पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् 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 तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि सुनिश्चितम् यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच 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 संन्यासः कर्मयोगश्च संन्यासः कर्मयोगश्च संन्यासः कर्मयोगश्च संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ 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 संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् तयोस्तु कर्मसन्न्यासात् तयोस्तु कर्मसन्न्यासात् तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते
तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। तीन बार। तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। श्री भगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। श्री अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्स नित्यसंन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयस्स नित्यसंन्यासी यो न द्वेष्टि न कांक्षति ज्ञेयस्स नित्यसंन्यासी यो न द्वेष्टि न कांक्षति। निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते ज्ञेयस्स नित्यसंन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते अर्जुन उवाच संन्यासं कर्मणां कृष्णं पुनर्योगं च शंससि यच्छेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। नित्यसंन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते।
साङ्ख्ययोगौ पृथक् बालाः साङ्ख्ययोगौ पृथक् बालाः साङ्ख्ययोगौ पृथक् बालाः साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति च प्रवदन्ति न पण्डिताः प्रवदन्ति न पण्डिताः प्रवदन्ति न पण्डिताः प्रवदन्ति न पण्डिताः साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् एकमप्यास्थितः सम्यक् एकमप्यास्थितः सम्यक् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् उभयोर्विन्दते फलम् उभयोर्विन्दते फलम् उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् ज्ञेयस्स नित्यसन्न्यासी नद्वयो न द्वेष्टे न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् यत्साङ्ख्यैः प्राप्यते स्थानम् यत्साङ्ख्यैः प्राप्यते स्थानम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते तद्योगैरपि गम्यते तद्योगैरपि गम्यते तद्योगैरपि गम्यते यत्साङ्ख्यैः प्राप्यते स्थानम् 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 तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च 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 यः पश्यति स पश्यति यः पश्यति स पश्यति यः पश्यति स पश्यति यः पश्यति स पश्यति एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति
एकं सांख्यं च योगं च यः पश्यति स पश्यति यत्सांख्यैः प्राप्यते स्थयो यत्सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति यत्सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति यत्सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यासितिरः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकं आस्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैराप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छेयेदयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथग् बालाः प्रवदन्ति न पण्डिताः एकमप्यासितिरः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो संन्यासस्तु महाबाहो संन्यासस्तु महाबाहो संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः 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 संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म विशुद्धात्मा योगयुक्तो विशुद्धात्मा बराबर तुम बराबर बोलता योगयुक्तो मुनिर्ब्रह्म योगयुक्तो मुनिर्ब्रह्म योगयुक्तो मुनिर्ब्रह्म योगयुक्तो मुनिर्ब्रह्म योगयुक्तो मुनिर्ब्रह्म मुनिर्ब्रह्म
बोलो ब्रह्म विजितात्मा जितेन्द्रिया नचिरेणाधिगच्छति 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 योगयुक्तो मुनिर्ब्रह्म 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 नचिरेणाधिगच्छति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति संन्यासस्तु यत्साङ्ख्ये प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा योगयुक्तो विशुद्धात्मा योगयुक्तो विशुद्धात्मा योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः विजितात्मा जितेन्द्रियः विजितात्मा जितेन्द्रियः विजितात्मा जितेन्द्रियः योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः योगयुक्तो विशुद्ध्रह्म योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा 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 कुर्वन्नपि न लिप्यते कुर्वन्नपि न लिप्यते कुर्वन्नपि न लिप्यते कुर्वन्नपि न लिप्यते सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः
Yoga yukto munir brahma archirena adhigacchati Yoga yukto visuddha atma vijita atma jitendriya sarva bhuta atma bhuta atma kulvannapi nalipyate naiva kinchit karomiti naiva kinchit karomiti naiva kinchit karomiti naiva kinchit karomiti yukto manyeta tattvavit yukto manyeta tattvavit yukto manyeta tattvavit yukto manyeta tattvavit naiva kinchit karomi iti yukto manyeta tattvavit naiva kinchit karomi iti yukto manyeta tattvavit Neiva kinchit karomi iti yukto manyeta tattvavit Neiva kinchit karomi iti yukto manyeta tattvavit